अथाष्टात्रिंशः सर्गः। प्रतिगृह्य च तत्सर्वमुपायनमुपाहृतम् वानरान् सान्त्वयित्वा च सर्वानेव व्यसर्जयत्। विसर्जयित्वा सहरीन् सहस्रान् कृतकर्मणः मेने कृतार्थमात्मानम् राघवम् च महाबलम्। स लक्ष्मणो भीमबलम् सर्ववानरसत्तमम् अब्रवीत् प्रश्रितम् वाक्यम् सुग्रीवम् सम्प्रहर्षयन्। किष्किन्धाया विनिष्क्राम यदि ते सौम्य रोचते। तस्य तद्वचनम् श्रुत्वा लक्ष्मणस्य सुभाषितम् सुग्रीवः परमप्रीतो वाक्यमेतदुवाचः। एवम् भवतु गच्छामस्थेयम् त्वच्छासने मया। तमेवमुक्त्वा सुग्रीवो लक्ष्मणम् शुभलक्षणम् विसर्जयामास तदा ताराद्याश्चैव योषितः। एहीत्युच्चैर्हरिवरान् सुग्रीवः समुदाहरत्। तस्य तद्वचनम् श्रुत्वा हरयः शीघ्रमाययुः। बद्धाञ्जलिपुटाः सर्वे ये स्युस्त्रीदर्शनक्षमाः। तानुवाच ततः प्राप्तान् राजार्कसदृशप्रभः। उपस्थापयत क्षिप्रम् शिबिकाम् मम वानराः। श्रुत्वा तु वचनम् तस्य हरयः शीघ्रविक्रमाः। समुपस्थापयामासु शिबिकाम् प्रियदर्शना। तामुपस्थापिताम् दृष्ट्वा शिबिकाम् वानराधिपः लक्ष्मणारुह्यताम् शीघ्रमिति सौमित्रिमब्रवीत्। इत्युक्त्वा काञ्चनम् यानम् सुग्रीवः सूर्यसन्निभम् बहुभिर्हरिभिर्युक्तमारुरोह स लक्ष्मणः। पाण्डुरेणातपत्रेण ध्रियमाणेन मूर्धनि शुक्लैश्च बालव्यजनैर्धूयमानैः समन्ततः। शङ्खभेरीनिनादैश्च बन्दिभिश्चाभिनन्दितः। निर्ययौ प्राप्य सुग्रीवो राज्यश्रियमनुत्तमा। स वानरशतैस्तीक्ष्णैर्बहुभिः शस्त्रपाणिभिः परिकीर्णो ययौ तत्र यत्र रामो व्यवस्थितः। सतम् देशमनुप्राप्य श्रेष्ठम् रामनिषेवितम् अवातरन्महातेजाः शिबिकायाः स लक्ष्मणः। आसाद्य च ततो रामम् कृताञ्जलिपुटोऽभवत्। कृताञ्जलौ स्थिते तस्मिन् वानराश्चाभवंस्तथा। तटाकमिव तम् दृष्ट्वा रामः कुड्मलपङ्कजम्। वानराणाम् महत्सैन्यम् सुग्रीवे प्रीतिमानभूत्। पादयोः पतितम् मूर्ध्ना तमुत्थाप्य हरीश्वरम्। प्रेम्णा च बहुमानाच्च राघवः परिषस्वजे। परिष्वज्य च धर्मात्मा निषीदेति ततोऽब्रवीत्। निषण्णम् तम् ततो दृष्ट्वा क्षितौ रामोऽब्रवीत्ततः। धर्ममर्थम् च कामम् च काले यस्तु निषेवते। विभज्य सततम् वीर स राजा हरिसत्तमा। हित्वा धर्मम् तथार्थम् च कामम् यस्तु निषेवते। स वृक्षाग्रे यथा सुप्तः पतितः प्रतिबुध्यते। अमित्राणाम् वधे युक्तो मित्राणाम् सङ्ग्रहे रतः। त्रिवर्गफलभोक्ता च राजा धर्मेण युज्यते। उद्योगसमयस्त्वेष प्राप्तः शत्रुनिषूदना। सञ्चिन्त्यताम् हि पिङ्गेश हरिभिः सह मन्त्रिभिः। एवमुक्तस्तु सुग्रीवो रामम् वचनमब्रवीत्। प्रणष्टा श्रीश्च कीर्तिश्च कपिराज्यम् च शाश्वतम्। त्वत्प्रसादान्महाबाहो पुनः प्राप्तमिदम् मया। तव देव प्रसादाच्च भ्रातुश्च जयताम्बरा। कृतम् न प्रतिकुर्याद्यः पुरुषाणाम् हि दूषकः। एते वानरमुख्याश्च शतशः शत्रुसूदना। प्राप्ताश्चादाय बलिनः पृथिव्याम् सर्ववानरान्। वृक्षाश्च वानराः शूरा गोलाङ्गूलाश्च राघवा। कान्तारवनदुर्गाणामभिज्ञाघोरदर्शनाः। देवगन्धर्वपुत्राश्च वानराः कामरूपिणः। स्वैः स्वैः परिवृताः सैन्यैर्वर्तन्ते पथि राघवा। शतैः शतसहस्रैश्च वर्तन्ते कोटिभिस्तथा। अयुतैश्चावृता वीरशङ्कुभिश्च परन्तप। अर्बुदैरर्बुदशतैर्मध्यैश्चान्त्यैश्च वानराः।
समुद्राश्च परार्धाश्च हरयो हरियूथपाः आगमिष्यन्ति ते राजन्महेन्द्रसमविक्रमाः मेघपर्वतसङ्काशा मेरुविन्ध्यकृतालयाः ते त्वामभिगमिष्यन्ति राक्षसं योद्धुमाहवे निहत्य रावणम् युद्धे ह्यानयिष्यन्ति मैथिली ततः समुद्योगमवेक्ष्य वीर्यवान् हरिप्रवीरस्य निदेशवर्तिनः बभूव हर्षात् वसुधाधिपात्मजः प्रबुद्धनीलोत्पलतुल्यदर्शनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 38 सर्गः।